श्रीमाधवी काननस्थे गर्भरक्षाम्बिके पाहि भक्तां स्तुवन्तीम्। वापीतटे वामभागे वामदेवस्य देवस्य देवी स्थिता त्वं मान्या वरेण्या वदान्या पाहि गर्भस्थजन्तून् तथा भक्तलोकान्। श्रीमाधवी काननस्थे गर्भरक्षाम्बिके पाहि भक्तां स्तुवन्तीम्। श्रीगर्भरक्षापुरे या दिव्यसौन्दर्ययुक्ता सुमाङ्गल्यगात्री धात्री जनित्री जनानां दिव्यरूपां दयाद्र्यां मनोज्ञां भजे त्वाम्। श्रीमाधवी काननस्थे गर्भरक्षाम्बिके पाहि भक्तां स्तुवन्तीम्। आषाढमासे सुपुण्ये शुक्रवारे सुगन्धेन गन्धेन लिप्ता दिव्याम्बरा कल्पवेशा वाजपेयादियागस्थ भक्तैः सुदृष्टा। श्रीमाधवी काननस्थे गर्भरक्षाम्बिके पाहि भक्तां स्तुवन्तीम्। कल्याणदात्रीं नमस्ते वेदिकाढ्या स्त्रियां गर्भरक्षां क्रीत्वाम्। बालैः सदा सेविताङ्घ्रीं गर्भरक्षार्थमारादुपेतारुपैताम्। श्रीमाधवी काननस्थे गर्भरक्षाम्बिके पाहि भक्तां स्तुवन्तीम्। ब्रह्मोत्सवे विप्रवीथ्यां वाद्यघोषेण तुष्टां रथे सन्निविष्टां सर्वार्थदात्रीं भजेऽहं देववृन्दैरपीड्यां जगन्मातरं त्वां। श्रीमाधवी काननस्थे गर्भरक्षाम्बिके पाहि भक्तां स्तुवन्तीम्। एतत्कृतं स्तोत्ररत्नं दीक्षितानन्तरामेण देव्याश्चतुष्ट्यै नित्यं पठेद्यस्तु भक्त्या पुत्रपौत्रादिभाग्यं भवेत्तस्य नित्यं। श्रीमाधवी काननस्थे गर्भरक्षाम्बिके पाहि भक्तां स्तुवन्तीम्।